एकं ब्रह्मैव द्वितीयं समस्तं सत्यं सत्यं नेह न नास्ति किञ्चित् एको रुद्रो न द्वितीयोवतस्ते तस्मेदेकं त्वां प्रपद्ये महेशं कर्ता हर्ता त्वां हि सर्वस्य शम्भो नानारूपेषु एकरूपोऽपि अरूपः यद्वत् प्रत्यग्धर्म एकोऽपि अनेकः तस्मात् नान्यं त्वां विनेशं प्रपद्ये रज्जो सर्पः सुत्तिकायं च रौप्यं नीरैः पूरः तन्मृगाह्ये मरीचौ यद्वत् त्वद्वत् विक्षक् एषः प्रपञ्चः यस्मिन् ज्ञाते त्वं प्रपद्ये महेशम् तूये शैत्यं दाहकत्वं च वह्नौ भानौ प्रसादः पुष्पे गन्धः दुग्धमध्येऽपि सर्पिः यतत् शम्भो त्वं ततः त्वां प्रपद्ये शब्दं गृहन्नासि आश्रवः त्वम् हि जिग्रीहि अग्राणः त्वं व्यग्रीहि आयासि दूरात् व्यक्षः पश्येऽह त्वां रसज्ञोऽपि अजिह्वः कः त्वाम् सम्यक् अतः त्वां प्रपद्ये त्वाम् ईशा साक्षात् विवेद नो वा विष्णुः नो नो योगीन्द्रः नेन्द्रा मुख्यात् च देवः भक्तो वेद त्वाम् अतस्त्वां प्रपद्ये नो ते गोत्रं नैषा जन्मापि नाख्या नो वा रूपं नैव शीलं न तेजः इत्थम् भूतोऽपि ईश्वरः त्वं त्रिलोक्यः सर्वान् कामान् पूरये तत भजे त्वाम् त्वत्वहा सर्वं त्वं हि सर्वं स्मरारे त्वं गौरी सह त्वं च नग्नः अतिशान्तः त्वं वयोवृद्धः त्वं युवा त्वं च बालः तत्त्वं यत्किं नासि अतः त्वां नतोऽहम्